श्रीबाला मन्त्रगर्भाष्टकम्। ऐङ्काररूपिणीं सत्याम् ऐङ्काराक्षरमालिनीम् ऐं बीजरूपिणीं देवीं बालादेवीं नमाम्यहं। वाग्भवां वारुणीपीतां वाचा सिद्धिप्रदां शिवां बलिप्रियां वरालाढ्यां वन्दे बालां शुभप्रदां। लाक्षारसनिभां त्रयक्षां ललञ्जिह्नां भवप्रियां लम्बकेशीं लोकदात्रीं बालां द्रव्यप्रदां भजे। ऐकारस्तां यज्ञरूपां यूं रूपां मन्त्ररूपिणीं युधिष्ठिरां महाबालां नमामि परमार्थदां। नमस्तेस्तु महाबालां नमस्ते शङ्करप्रियां नमस्तेस्तु गुणातीतां नमस्तेस्तु नमो नमः। महामणिं मन्त्ररूपां मोक्षदां मुक्तकेशिनीं मां सांशी चन्द्रमौलिं च स्मरामि सततं शिवां। स्वयंभुवां स्वधर्मस्थां स्वात्मबोधप्रकाशिकां स्वर्णाभरणदीप्ताङ्गं बालां ज्ञानप्रदां भजे। हा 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 शब्दनिरतां हास्यां हास्यप्रियां विभुं हुङ्काराहैत्यखण्डाख्यां श्रीबालां प्रणमाम्यहम्। इत्यष्टकं महापुण्यं बालायाः सिद्धिदायकं ये पठन्ति सदा भक्त्या गच्छन्ति परमां गतिम् इति कुलचूडामणितन्त्रे श्रीबालमन्त्रगर्भाष्टकम्।